विदिताखिलशास्त्रसुधा जलधे महितोपनिषत्कथितार्थनिधे हृदये कलये विमलं चरणं भवशङ्करदेशिकमे शरणं करुणावरुणालय पालय मां रचिताखिलदर्शनतत्त्वविदं भवशङ्करमे शरणम् भवता जनता सुहिता भविता निजबोधविचारणचारुमते कलयेश्वरजीवविवेकविदं भवशङ्करदेशिकमे शरणम् भव एव भवानिति मे नितरां समजायत चेतसि कौतुकिता मम वारयमोहमहाजलधिं भवशङ्करदेशिकमे शरणम् सुकृतेऽधिकृते बहुधा भवतो भविता पददर्शनलालसता अतिदीनमिमं परिपालय मां भवशङ्करदेशिकमे शरणम् जगतीमवितुं कलिता कृतयो विचरन्ति महामहसश्चलतः अहि मां शूरिवात्रविभासि गुरो भवशङ्करदेशिकमे शरणम् गुरुपुङ्गवपुङ्गवकेतनते समतामयतां न हि कोऽपि सुधीः शरणागतवत्सलतत्वनिधे भवशङ्करदेशिकमे शरणम् विदितानमया न मया विशदैककला न च किञ्चन काञ्चनमस्ति गुरो द्रुतमेव विधेहि कृपां सहजाम्भव शङ्करदेशिकमे शरणम्